पृष्ट्वन्तधर्म इह देव मनःसुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहावसनं तु सन्ध्ये शेफः प्रजापतिरसौ वृषणौ च मित्रः श्रोणिस्थलं मृगगणाः पदयोर्नखास्ते हस्त्युष्ट्रसैन्धवमुखागमनं तु कालः विप्रादिवर्णभवनं वदनाब्जबाहुच्चारूरुयुग्मचरणं करुणाम्बुदे ते पृष्टं तु अधर्मः इह देव मनः सुधांशुः अव्यक्तम् एव हृदयाम्बुजम् अम्बुजाक्ष कुक्षिः समुद्रनिवहाः वसनं तु सन्ध्ये शेफः प्रजापतिः असौ वृषणौ च मित्रः श्रोणिस्थलं मृगगणाः पदयोः नखाः ते हस्त्युष्ट्रसैन्धवमुखाः गमनं तु कालः विप्रादिवर्णभवनं वदनाब्जबाहु चारूरुयुग्मचरणं करुणाम्बुधे ते हस्त्युष्ट्रसैन्धवमुखाः विप्रादिवर्णभवनं वदन अब्जबाहुचारु ऊरुयुग्मचरणं वदनाब्जबाहुचारूरुयुग्मचरणं. हरे कृष्ण.